भद्रं कर्णेभिः शृणुयाम देवा भद्रं स्थिरैरङ्गैस्तुष्टुवागुंसस्तनो विर्वसेमहि देवहितं जदायुः वन्ति देवा दद्रानशकराजरसन्दनो नाम पुत्रासो यदमिदरो भवन्ति मानो मध्यारीरिकदायुमन्तो आदित्यौरादितिरन्तरकमदितिर्माता सपिता सपुत्रः विश्वे देवा पंचजनानादिर्जातमदिर्जडवामाद्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्ति वरदयः शान्तिर्विद्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शिव शान्तिः श्यामा शान्तिरेधि जतो यतः समीहते ततो न अभयङ्करो षण्णः वसुभ्यः विश्वानि देवसवितुर्दुरितानि वराशुभद्रान् ॐ श्रीमन्महा ओम श्रीमन्महागणाधिपतये नमः महेश्वराभ्यां नमः निवारणाभ्यां नमः ऋणगर्भाभ्यां सुजीवरंजराभ्यां नमः आभ्यो नमः भ्यो नमः आभ्यो नमः आभ्यो नमः देवाभ्यो नमः रणगौलेभ्यो नमः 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 नमो नमः लंबोदरश्च विकटो विघ्ननाथो विनायकः दुर्गणाध्यक्षो बालचन्द्रो द्वादशैतानि नामानि यादवे यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सकलामरधरं देवा सतिवरणं चतुर्भुजां प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ते अभीष्टसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी सर्वदा सर्वकार्येषु नातितेषां मङ्गलमेषां हृदये स्थितो भगवान् मङ्गलायतनो लग्नश्रुतीनां तदेव ताराबलं चन्द्रबलं तदेव बलं दैवबलं तदेव लक्ष्मीपते ते स्मरामि वेदामिन्दीवरस्यामोदयस्तो जनार्दनः भद्रधिर्विजयोर्भोद्रिध्रुवानिधिर्मतिर्मम वेदानित्याभियुक्तानां योगक्षेमं वहाम्यहम्